శ్రీమన్నారాయణీయం ఏలావదు దశకం గ్రణ్యగర్భ ఉత్పత్తి సాంత్రానంద రాగం ఏవం దేవసదుర్దశాత్మక జగద్రూపేణ జాతపునః దస్యోత్వం ఖలు సత్యలోకనిలయే జాదోసి దాదా స్వయం యం సంది గ్రణ్యగర్భం అఖిల త్రైలోక్య జీవాత్మకం యో భూత్స్పీద తరజో వికార వికసన్ నానాశిశ్రుసారసక सोऽयं विश्वविसर्गदत्तहृदय सम्पश्यमानस्वयं बोधं कल्व नवाप्य विश्वविषयं सिन्दाकुलस्तस्तिवान् दावद्वं जगदाम्बदे तपदभित्येवं हिवैहायसि वाणी मेनमसिश्रव श्रुतिसुगां गुर्वं स्तव प्रेरणां कोऽसौ मामवदत् भुमानिधि जलापूर्णे जगन्मण्डले दिसु वीस्य किमप्यनिशीतवदा वाक्यार्थमुद्भस्यदा दिव्यं वर्षकसहस्रमातदपसा तेन त्वमाराधित तस्मै दर्शी तवानसि स्वनिलयं वैकुण्ठमेकाद्भुतं माया यत्र कदापि नो विगुरुदे पादे जगत्प्यो बहिः सोह क्रोध विमोह सात्वसमुखा भावास्तु दूरङ्गदा सान्द्रानन्दजरीस यत्र परमज्योतिर्प्रकाशात्मके दत्ते तामविभाविदं विजयदे वैकुण्ठरूपं विभो यस्मिन्नाम सदुर्भुजा हरिमणि श्यामा वदादत्विषु नानाभूषण रत्नदीपिदशिशो राजद्विमानालया भक्तिप्राप्त तदाविदो नदपदा दीव्यन्ति दिव्या जना दत्ते तामनिरस्त सर्वसमलं वैकुण्ठरूपं जयेत् नाना दिव्यवधूजनैरभिवृदा विद्युल्लदा तुल्यया विश्वोन्मादनकृत्य कात्रलदया विद्योदिता सान्दरा त्वत्पादाम्बुजसौरभैककुतुकात् लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवा दत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनात्यासिदं भास्वत्कोटिलसत्क्रीडकडकात्या कल्पति प्राकृति श्रीवत्साङ्गिदम् आत्तकौस्तुभ मणिछायारुणं कारणं विश्वेशां तव रूपमैश्चद विधि दत्ते विभो पातु मे कालाम्बोधकलाय कोमलऋषि चक्रेण चक्रं दिशाम् औरुण्वाणम् उदारमन्द हसिदस्यन्द प्रसन्नाननम् राजकम्बकधारी पङ्कजधर श्रीमद्भुजामण्डलं स्रष्टुदुष्टिकरं बभुस्तव विभोमत्रोगं दुद्वासयेत् दृष्ट्वा सम्प्रम कमलभूः त्वत्पादपादोरुहे हर्षावेश वसम्पदो निबदित प्रीत्या हृदाति भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूप परमिति आसष्ट तं त्वां भजे आदाम्रे शरणे विनम्रमतदं हस्तेन हस्ते स्पृशन् पोदस्ते भविदान सर्कविधिभिः बन्धोऽपि सञ्जायते इत्याभास्यगिरं प्रदोष्य निधरां सच्चित्तकूटस्वयं सृष्टौ तं समुदरय स भगवन् उल्लासयोल्लासदाम् नारायण गुरु भगवन् नमस्ते सर्वत्र गोविंद नाम संकीर्तनं गोविंदा गोविंदा श्री हरे नमः।